Hare Krishna. Live class, see that there are no disturbances. We are learning Srimad Bhagavatam, important verses. Today we will commence from 2.9.36 onwards. Repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Etavat eva Jignasyam Tattva Jignasuna Atmanaha Anvaya Vyatirekaabhyam Yat Syat Sarvatra Sarvada Etavat eva Jignasyam I plead not to cause disturbance while recording. I repeat the first line. Etavat eva Jignasyam Tattva Jignasunatmanaha Anvaya Vyatirekaabhyam Yat Syat Sarvatra Sarvada Etavat eva Jignasyam Tattva Jignasuna Manaha Anvaya Vatirekaabhyam Yat Syat Sarvatra Sarvada Entire shloka. Etavat eva Jignasyam Tattva Jignasunatmanaha Anvaya Vyatirekaabhyam Yat Syat Sarvatra Sarvada A person who is searching after the supreme absolute truth, the personality of Godhead, must certainly search for it up to this in all circumstances, in all space and time, and both directly and indirectly. Etavat eva jignasyam Etavat eva jignasyam Tattva jignasunatmanaha Tattva jignasunatmanaha
अन्वय व्यतिरेकाभ्याम् अन्वयव्यतिरेकाभ्याम् अन्वय व्यतिरेकाभ्याम् अन्वयव्यतिरेकाभ्याम् यत् सर्वत्र सर्वदा यस्यात् सर्वत्र सर्वदा यत् सर्वत्र सर्वदा यस्यात् सर्वदा 2 lines एतावत् एव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः एतावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः एतावत् एव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः एतावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वय व्यतिरेकाभ्याम् यत् सर्वत्र सर्वदा अन्वयव्यतिरेकाभ्याम् यस्यात् सर्वत्र सर्वदा अन्वय व्यतिरेकाभ्याम् यत् सर्वत्र सर्वदा अन्वयव्यतिरेकाभ्याम् यस्यात् सर्वत्र सर्वदा श्लोक एतावत् एव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वय व्यतिरेकाभ्याम् यत् सर्वत्र सर्वदा एतावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्याम् यस्य सर्वत्र सर्वदा एतावत् एव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वय व्यतिरेकाभ्याम् यत् सर्वत्र सर्वदा एतावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यम् अन्वयव्यतिरेकाभ्याम् यस्यात् यस्यात् सर्वत्र सर्वदा Next important verse. It is from chapter 10, Bhagavatam answer to all questions. Verse number 2.10.6. Nirodha निरोधः asya अस्य anushayanam अनुशयनम् atmanaha आत्मनः saha सह shaktibihi शक्तिभिः muktihi मुक्तिः hitva हित्वा anyatha अन्यथा rupam रूपं स्वरूपेण स्वरूपेण व्यवस्थितिः व्यवस्थितिः निरोधोस्यानुशयनम् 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 निरोध्योस्यानुशयनम् आत्मनः सह शक्तिभिः आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपम् मुक्तिर्हित्वान्यथा रूपम् स्वरूपेण व्यवस्थितिः स्वरूपेण व्यवस्थितिः
निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः निरोध्योऽनुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वा यथा रूपं स्वरूपेण व्यवस्थितिः मुक्तिर्हित्वा यथा रूपं स्वरूपेण व्यवस्थितिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः मुक्तिर्हित्वा यथा रूपं स्वरूपेण व्यवस्थितिः। पूरा श्लोक निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपेण व्यवस्थितिः Translation. The merging of the living entity along with his conditional living tendency with the mystic lying down of the Mahavishnu is called the winding up of the cosmic manifestation. Liberation is the permanent situation of the form of the living entity after he gives up the changeable gross and subtle material bodies. Nirodhasyanusayanam निरोधोऽस्यानुशयनम् Nirodhosyanusayanam निरोधोऽस्यानुशयनम् Atmanas saha shaktibihi आत्मनः सह शक्तिभिः Atmanas saha shaktibihi आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपम् मुक्तिर्हित्वान्यथा रूपम् मुक्तिर्हित्वान्यथा रूपम् मुक्तिर्हित्वान्यथा रूपम् स्वरूपेण व्यवस्थितिः स्वरूपेण व्यवस्थितिः स्वरूपेण व्यवस्थितिः स्वरूपेण व्यवस्थितिः दो लाइन निरोधास्यानुशयनम् आत्मनः सह शक्तिभिः निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपम् स्वरूपेण व्यवस्थितिः मुक्तिर्हित्वान्यथा रूपम् स्वरूपेण व्यवस्थितिः मुक्तिर्हित्वान्यथा रूपम् स्वरूपेण व्यवस्थितिः मुक्तिर्हित्वान्यथा रूपम् स्वरूपेण व्यवस्थितिः पूरा श्लोक निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपम् स्वरूपेण व्यवस्थितिः
निरोधोऽस्वानुशयनम् आत्मनः मुक्तिर्हेत्वा यथारूपं स्वरूपेण व्यवस्थितिः निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः निरोधोऽस्वानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वा यथारूपं स्वरूपेण व्यवस्थितिः. With this, we have completed the important verses from Canto 2. आज सीखा हुआ दोनों श्लोक का एक बार मेरे से पारायण होगा. 2.9.36 एतावत् जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः अन्वय व्यतिरेकाभ्याम् यत् स्यात् सर्वत्र सर्वदा. 2.10.6 निरोधोऽस्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः. Repeat after. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Rama Rama,